नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं वृद्धिरादैश्च अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके ङिति च दीधीवे वीटां हलोऽनन्तरा संयोगः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उन्यः ऊ ईदूतौ च सप्तम्यर्थे दाधाघदाप आद्यन्तवदेकस्मिन् अच्सन्धिप्रकरणे अन्तिमः अंशः प्रकृतिभावः अस्माभिः अधीयमानः अस्ति। प्रकृतिभावस्य मुख्यं सूत्रमस्ति प्लुतप्रगृह्या अचि नित्यम्। प्लुताः प्रगृह्याश्च अचिपरे नित्यं प्रकृत्या भवन्ति इति सूत्रस्य अर्थः। अर्थात् प्लुतस्य अथवा प्रगृह्यस्य अचिपरे यः यः सन्धिः प्राप्तः गुणः वृद्धिः पूर्वरूपं सवर्णदीर्घः इत्यादि यः कोऽपि सन्धिः तस्य नियमाः सन्ति चेदपि सः सन्धिः न भवति। प्लुतः प्रकृत्या तिष्ठति, प्लुतरूपेणैव तिष्ठति, अन्यैः स्वरैः सह योजनेन तस्य विकारः न भवति। एवमेव प्रगृह्यः अपि प्रकृत्या तिष्ठति, तस्य परिवर्तनं न भवति इत्यर्थः। तत्र प्लुतो नाम कः? ऊकालोज्ह्रस्वदीर्घप्लुतः इति सूत्रेण त्रिमात्रः वर्णः प्लुतः इत्युच्यते। कुत्र भवति तादृशः वर्णः इति चेत् एकं सूत्रम् अस्माभिः दृष्टं, दूरात् धूते च। दूरात् सम्बोधने वाक्यस्य टेः प्लुतः भवति, विकल्पेन भवति। यदा प्लुतः भवति तदा सन्धिर्न भवति, प्रकृतिभावः भवति इत्यर्थः। तत्र आगच्छ कृष्णा अत्र गौश्चरति इति उदाहरणं प्रदर्शितम्। अत्र आगच्छ कृष्णा इति वाक्यस्य टेः अकारस्य दूराद्धूते च इत्यनेन प्लुतः भवति। तस्य प्लुतस्य अचि अकारे परे सवर्णदीर्घसन्धिः प्राप्नोति। अकस्सवर्णे दीर्घः इत्यनेन अयम् अक् वर्णः अग्रे सवर्णः अच् अस्ति, तथापि प्लुतप्रगृह्या अचि नित्यम् इति सूत्रेण नित्यं प्रकृतिभावः भवति इति सूत्रस्य अर्थः। इदं प्लुतांशस्य उदाहरणं भवति। अस्तु, प्रगृह्यः नाम कः तर्हि इति चेत् प्रगृह्यः इति संज्ञा भवति। यथा व्याकरणशास्त्रे वृद्धिः गुणः इत्यादि संज्ञाः सन्ति, एवं प्रगृह्यः इति काचित् संज्ञा अस्ति। कस्य भवति प्रगृह्यसंज्ञा इति चेत् इदानीमेव अष्टाध्यायीं पठितवन्तः। ईदूदे द्विवचनं प्रगृह्यम् इति आरभ्य ईदूतौ च सप्तम्यर्थे इति सूत्रपर्यन्तमपि प्रगृह्यसंज्ञा विधीयते। एते सर्वेपि प्रगृह्याः भवन्ति इत्यर्थः। तत्र कानिचन मुख्यसूत्राणि अस्माभिः अधीयन्ते। प्रथमम् अस्ति ईदूदे द्विवचनं प्रगृह्यम् इति। कः अर्थः? ईकारान्तम् ऊकारान्तम् एकारान्तं द्विवचनं यद्भवति तस्य प्रगृह्यसंज्ञा भवति इत्यर्थः। इदं सुबन्ते तिङन्ते उभयत्र भवितुम् अर्हति। हरी एतौ, हरिः हरीहरयः, हरी इत्यत्र द्विवचनान्तः शब्दः, तत्र ईकारः अस्ति अन्ते, अतः प्रगृह्यसंज्ञा भवति। अग्रे अच् अस्ति चेत् सन्धिः न भवति, प्रकृत्या तिष्ठति, प्लुतप्रगृह्या अचि नित्यम् इति। अत्र सर्वत्र सूत्रद्वयं स्मर्तव्यम्। ईदूदे द्विवचनं प्रगृह्यम् इति संज्ञासूत्रं। तेन किमुच्यते?
अत्र ईकारस्य प्रगृह्यम् इति संज्ञा एव दीयते। अनेन अन्यत् किमपि न क्रियते, कर्तुं न शक्यते। संज्ञासूत्रम् इत्यतः केवलं प्रगृह्यम् इति नाम एव दीयते अनेन सूत्रेण। प्रगृह्य संज्ञाम् आश्रित्य प्लुतप्रगृह्य अचिनित्यम् इति सूत्रेण सन्ध्यभावः बोध्यते। So this sutra only labels it a pragrihya. So what? So on seeing the label pragrihya, pluta pragrihya achinityam kicks into play and it prevents any sandhi operation by saying prakritya bhavati. This will be retained as it is. Vishnu, Vishnuhu, Vishnu, Vishnavaha. Vishnu iti द्विवचनम् ऊकारान्तम् अस्ति। गंगे इति एदन्तं द्विवचनम् अस्ति। यथा उक्तं वन्देते इति वन्दते, वन्देते, वन्दन्ते, तत्र तिङन्ते अपि इदं भवितुम् अर्हति। वन्दावहे इत्यादिषु सर्वत्र भवति। इदानीम् अग्रिमं सूत्रमस्ति। ईदूरे द्विवचनं प्रगृह्यम् इति प्रथमाध्याये प्रथमपादे 11 सूत्रं। 12 सूत्रमस्ति अदसो मात् इति। ईदूरे द्विवचनं प्रगृह्यम् इति पूर्वतनं सूत्रं प्रगृह्यम् इति अनुवर्तते। इदमपि संज्ञासूत्रमस्ति। प्रगृह्य संज्ञा अनेन सूत्रेण अपि विधीयते। किमुच्यते? अस्मात् परौ ईदूतौ प्रगृह्यौ स्तः। मात् इति पंचमी अस्ति। मात् इत्युक्ते मकारात् इत्यर्थः। म मकारः, मकारात्। कुत्र मकारात्? अदसः। अदसः इति षष्ठी। अदस् शब्दस्य यः मकारः तस्मात् परयोः ईकार ऊकारयोः प्रगृह्य संज्ञा दीयते। अदस् शब्दे मकारात् परयोः ईकार ऊकारयोः प्रगृह्य संज्ञा अनेन सूत्रेण दीयते। अस्मात् इत्युक्ते अदस् शब्दस्य मकारात् परौ ईदूतौ प्रगृह्यौ स्तः। किम् उदाहरणम्? अमी ईशाः रामकृष्णा वमू आसाते इति उदाहरणम्। एतस्मात् पूर्वम् अदस् शब्दं पश्यामः। अदस् शब्दः सर्वनामशब्दः, सकारान्तः शब्दः। तत्र लिङ्गत्रये अपि रूपाणि सन्ति। पुल्लिङ्गरूपं पश्यामः। असौ, अमु, अमी, अमुम्, अमु, अमून्, अमुना, अमूभ्याम्, अमीभिः इत्यादि रूपाणि सन्ति। अत्र किम् अपेक्षितं? मात् परौ मकारात्। अत्र पश्यामः चेत् प्रथमा विभक्तौ एकवचनं विहाय अन्यत्र सर्वत्रापि मकारः अस्ति। तत्र मकारात् अनन्तरम् ईकारः ऊकारः वा भवेत् इति अनेन उच्यते। तत्तु बहुत्र अस्ति, यथा अमूभ्याम् इत्यादिषु अपि अस्ति, किन्तु तत्र सर्वत्र प्रयोजनं नास्ति। किमर्थम्? अमूभ्याम् इति पश्यामः चेत् अत्र अदस् शब्दस्य मकारात् परः ऊकारः अस्ति, किन्तु अग्रे भ्याम् इत्यत्र प्रत्ययः एव अस्ति। यू कैनॉट हैव एन अच् देयर। प्रगृह्य संज्ञायाः किं प्रयोजनम्? अचि परे प्रकृतिभावः प्रयोजनं भवति। अन्यत्र कुत्रापि अच् परकत्वं न शक्यते। कुत्र अस्ति इति चेत् त्रिषु स्थलेषु दृश्यते। अमू, अमू, अमी, असौ, अमू, अमी। अतः वस्तुतः अमू, अमी इत्येव अस्य सूत्रस्य उदाहरणम्। तदेव तत्र दृष्टम्। अत्र किमस्ति? अदस् शब्दः, मकारात् अनन्तरम् ऊकारः अस्ति, ईकारः अस्ति। तत्र अदसोमात् इति सूत्रेण प्रगृह्य संज्ञा भवति। ततः प्लुतप्रगृह्य अचिनित्यम् इत्यनेन प्रकृतिभावे अमी ईशाः।
अत्र सवर्णदीर्घः न भवति। अमी ईशाः, अमी इत्यस्य अनेन प्रगृह्यसंज्ञा अस्ति। अत्र वस्तुतः ईकारस्य अमी इत्यत्र यः ईकारः तस्य प्रगृह्यसंज्ञा अस्ति। अग्रे अचिपरे सन्धिः न भवति। तथैव रामकृष्णौ अमू आसाते, अमू आसाते इति प्रयोगः आस्ते आसाते आसते, आसाते इति आस् धातोः प्रथमपुरुषे द्विवचनान्तं रूपम्। उपविशतः इत्यर्थः। उपविशति उपविशतः, आस्ते आसाते, अमू असौ अमू अमू आसाते, अमू रामकृष्णौ उपविशतः इत्यर्थः। अत्रापि अरसोमात् इत्यनेन प्रगृह्यसंज्ञा भवति। अधः शब्दस्य अर्थः सः इत्यर्थः प्रायेण स्वीकर्तुं शक्यते। तत्र सूक्ष्मः भेदः सर्वनामशब्दाः वस्तुतः चत्वारः सन्ति। तद्, एतत्, इदम्, अदस्। एतेषां परस्परं कः भेदः इत्यत्र वस्तुतः काचित् कारिका अस्ति। इदानीं वक्तव्यं वा न जाने, किन्तु वदामि। तत्र चत्वारः सर्वनामशब्दाः, सः एषः, प्रायेण वयं तयोः द्वयोः एव उपयोगं कुर्मः। विशिष्य अस्मिन् काले व्यावहारिकसंस्कृते द्वयोरेव क्रियते। दूरे अस्ति चेत् तद् शब्दः, समीपे चेत् एतद् शब्दः इति। यदा इदम् अदस् एतयोरपि प्रयोगः क्रियते, एतद् इदम् एतयोः पर्यायत्वेन प्रयोगः सामान्यतः दृश्यते। एवं तद् अदस् तयोः पर्यायत्वेन। अतः दूरे स्थिते असौ अथवा सः, समीपे स्थिते अयम् अथवा एषः इति प्रयोगः दृश्यते। किन्तु तत्र इतोपि सूक्ष्मः भेदः विद्यते। कोविदवर्गे पाठितम् इति केनचित् उच्यते, अहं न स्मरामि। अस्ति चेत् अहं तस्य लिङ्क् कोऽपि शेर् करोति चेत् अहम् अग्रे वक्ष्यामि, तत्र द्रष्टुमर्हन्ति। So there is a subtle difference between the four sarvanamas. दूरे इति अर्थः सः इत्यर्थे असौ, एवं तौ इत्यर्थे अमू इति स्वीकर्तुं शक्यते without getting into details. Okay. तर्हि सूत्रस्य अर्थः अवगतः। तत्र प्रश्नाः भवन्ति। अरसोमात् इति सूत्रं तथा सरलं नास्ति। यद्यपि सामान्यतः पश्यामः चेत् अर्थः अवगम्यते, तत्र बहवः सूक्ष्मांशाः सन्ति। भाष्ये महती चर्चा एव प्रवर्तते। अत्र एकः अंशः स्वीकृतः अस्ति दलकृत्यरूपेण। मात् किम् इति प्रश्नः। प्रश्नस्य किं तात्पर्यम्? अत्र किमुच्यते? ईकारः ऊकारः। सूत्रस्य कः अर्थः? अदसः मकारात् परः ईकारः ऊकारः प्रगृह्यसंज्ञः भवति इत्युच्यते। वयं गत्वा अधशब्दं पश्यामः चेत् यत्र कुत्रापि ऊकारः ईकारः अस्ति, मकारात् परः एव अस्ति. So the U or E is always preceded by makara. तद्विना तु नास्त्येव। सर्वदा ईकारः ऊकारः मकारात् परः एव अस्ति। तर्हि विशिष्य मात् इति किमर्थं वक्तव्यम् इति प्रश्नस्य आशयः। अदसः इत्येव उच्यते चेत् अधशब्दस्य ईकारः ऊकारः प्रगृह्यसंज्ञकः भवति इत्यर्थः लभ्यते। तत्र मात् इति विशिष्य विशेषणं किमर्थं दीयते इति प्रश्नः। मात् किम्? अधशब्दस्य सर्वाणि ईकारान्त ऊकारान्त रूपाणि मकारपूर्वाणि, अर्थात् ईकारात् पूर्वम् ऊकारात् पूर्वं मकारः भवत्येव। तत्र मात् इति किमर्थं विशिष्य वक्तव्यम् इति प्रश्नः। तस्य उत्तरम् अमुकेऽत्र इत्यस्ति। अहं वदामि,
झटिति न अवगम्यते चेत् चिन्ता नास्ति। वस्तुतः मया यदा अधीतं महाभाष्यम् अधीत्य एव अस्य वाक्यस्य अर्थः अवगतः। भट्टोजीदीक्षितस्य इदं यद्यपि लघुकौमुद्याम् अस्ति, सिद्धान्तकौमुद्याः एव पङ्क्तिः वरदराजेनापि स्वीकृता। अत्यन्तं विशिष्टा भवति भट्टोजीदीक्षितस्य वृत्तिः। तत्र एका किं सामान्यतः उक्तिः विद्यते, कौमुदी यदि कण्ठस्था वृथा भाष्ये परिश्रमः। यदि कौमुदी पङ्क्तिः कण्ठगता अस्ति, भाष्ये श्रमः एव न भवति। किमर्थं? भाष्यस्य सारं निष्पीड्य तेन एकैका पङ्क्तिः अपि रचिता अस्ति इति। इदम् अत्यन्तं तत्र उदाहरणं भवितुम् अर्हति। तत्तु इदानीं प्रायः न ज्ञायते, किन्तु यदा वयं भाष्यं पठामः, भाष्ये प्रायः किं 4 पृष्ठेषु अथवा 5 पृष्ठेषु विस्तरेण या चर्चा भवति, तत्सर्वमपि संगृह्य एकामेव पङ्क्तिं लिखति भट्टोजी दीक्षितः। अत एव सिद्धान्तकौमुदी, वैयाकरणानां ये सिद्धान्ताः, अन्ते यः निश्चयः, तत् संगृह्य सिद्धान्तकौमुद्याम् उच्यते भट्टोजी दीक्षितेन इति। अत्रापि एवमेव। तत्र प्रश्नः मात् किं सूत्रे केवलम् अदसः इत्युच्यते चेत् अर्थः सिद्ध्यति, यतोहि सर्वदा सः ईकारः ऊकारः वा मकारात् परः एव भवति। विशिष्य मात् इति किमर्थम् उच्यते इति प्रश्नः। तत्र तस्य उत्तरत्वेन प्रत्युदाहरणत्वेन ददाति अमुकेत्र इति। कः आशयः? मात् इति नास्ति चेत् अमुकेत्र इत्यत्रापि प्रकृतिभावः प्रसज्येत, प्राप्नुयात् इति। अत्र नेष्यते, यतोहि सन्धिः कृतः अस्ति। अमुके अत्र, अमुकेत्र इत्यत्र एङः पदान्तादति इत्यनेन पूर्वरूपसन्धिः कृतः अस्ति। सः सन्धिः न स्यात्। अत्रापि प्रकृतिभावस्य प्राप्तिः स्यात्. It's a hypothetical answer. If you remove the math from this sutra, even in amuketra, you will have a problem because you will get prakriti bhava. That is the answer. How is it that you will get prakriti bhava here is the question now. So what is this amuke? Tatah purvam amuke iti kim iti ज्ञातव्यम्. तत्र अमुके इति कश्चित् विशिष्टः प्रत्ययः अस्ति, अकच् प्रत्ययः इति। अकच् प्रत्ययः तद्धित प्रत्ययः, सः स्वार्थे भवति इत्युच्यते। अर्थात् इदानीं सर्व इति शब्दः अस्ति, सर्व शब्दात् स्वार्थे वयम् अकच् प्रत्ययं कुर्मः चेत् सर्वकः इति भवति। एवमेव एतद् एषः इत्यस्ति, तत्र वयम् अकच् प्रत्ययं कुर्मः चेत् एषकः इति भवति। अत्र अर्थः न भिद्यते। एषः इत्यस्य यः अर्थः, स एव एषकः इत्यस्यापि अर्थः। वस्तुतः एतत् बहु प्रसिद्धम् उदाहरणम् अस्ति, बालः बालकः। तत्र अकच् न, तत्र एतत् सदृशः भिन्नः प्रत्ययः क प्रत्ययः स्वार्थे इत्युच्यते। क इति एकः प्रत्ययः अस्ति, अकच् इति अपरः प्रत्ययः अस्ति। द्वौ अपि तद्धित प्रत्ययौ। सामान्यशब्देभ्यः क प्रत्ययः भवति, सर्वनामशब्देभ्यः अकच् प्रत्ययः भवति इति विवेकः। तयोः सूक्ष्मभेदाः सन्ति, इदानीं तत्र न प्रविशामः। किं तात्पर्यं? बाल बालक इति अर्थः समानः भवति, अर्थे भेदः नास्ति। एवमेव अत्र सर्वनामशब्देभ्यः यदा अकच् प्रत्ययः भवति, सर्वकः एषकः इत्यादि रूपाणि भवन्ति। एषः अकच् प्रत्ययः कुत्र भवति इति चेत् प्राक् टेः इत्यस्ति।
ति संज्ञां वयं जानीमः। अदस् शब्दः अस्ति, अदस् शब्दे ति संज्ञा कस्य भवति? अस् इत्यस्य भवति। सो अद् अस्, अदस् इत्यत्र अद् इत्यस्ति, अस् इति टी भागः अस्ति। टेः प्राक्, टेः पूर्वम् अकच् इति प्रत्ययः भवति, तदेव अत्र दर्शितम्। अद् अक् अस् इति भवति। अदकस् इति इदानीं शब्दः। यथा अदस् इति एकः शब्दः अस्ति, तस्मिन्नेव अर्थे अदकस् इति अपरः शब्दः इदानीं निष्पन्नः। एषः स एव वा भिन्नः वा इति चेत् तन्मध्यपतिताः तद्ग्रहणेन गृह्यन्ते इति परिभाषा व्याकरणशास्त्रे अस्ति। अतः अयमपि अधशब्दः एव इति अङ्गीक्रियते। यथा अधशब्दस्य सर्वनामसंज्ञा अस्ति, एवम् अस्यापि शब्दस्य सर्वनामसंज्ञा भवति। So basically what it means is there is a very special tadhita pratyaya called akach, which can be added to all sarvanamas. It will generate a slightly different word, which is also, it can be treated like a variant of the same word. So you have sarva, sarvaka is another variant of sarva. There is no change in meaning, only the form will change. So similarly for others, we have an variant called adakas. Now this adakas, just like you have asau, amu, ami, अदकस् इत्यापि रूपाणि इत्यस्यापि रूपाणि भवन्ति, तत्र अमुके इति रूपं भवति। ओके, सो अमुके इति अधशब्दस्य प्रथमा विभक्तौ बहुवचने रूपं भवति। एतावद् आदौ अवगन्तव्यम्। So as I said, it is a bit difficult to take in for the first time. Please listen, then go back and listen again. You will understand. It's not a very major part, so it's okay. Don't worry too much about it. So amuke atra. Now what is our question? Amuke iti kim iti idanim avagatam. Amuke iti adashabdah. अधशब्दस्य प्रथमा विभक्तौ बहुवचने रूपद्वयं भवति इति चिन्तयामः। केवलम् अधशब्दः अस्ति चेत् अमी इति रूपं भवति, असौ अमु अमी इति। किन्तु अदकस् इति शब्दः अस्ति चेत् तत्र अमुके इति रूपं भवति। इदानीम् अस्माकं कः प्रश्नः? इदानीं मात् इति मास्तु। सूत्रे वयं मात् इति डिलीट कुर्मः चेत् सूत्रं किमस्ति? अधसः इत्यस्ति। पूर्वतनं सूत्रं किमस्ति? ईदूदे द्विवचनं प्रगृह्यम् इत्यस्ति। इदानीम् अधसः पूर्वं किमासीत्? ईदूदेद् प्रगृह्यम्। अधशब्दस्य ईकार ऊकार एकाराः प्रगृह्यसंज्ञाः भवन्ति इति सूत्रार्थः भवति। अहम् इदानीं यद् वदामि तत्तु hypothetical case. So यदि सूत्रे मात् इति पदं नास्ति तर्हि केवलम् अधसः इति सूत्रं, पूर्वतनसूत्रात् ईदूदेद् इति एकं पदम् अनुवर्तते, प्रगृह्यम् इति अपरं पदम् अनुवर्तते। तदा कः अर्थः भवति? अधशब्दस्य ईकार ऊकार एकाराः प्रगृह्यसंज्ञकाः भवन्ति इत्यर्थः फलति। तदा किम् अस्ति? अत्र अमुके इत्यत्र अधशब्दस्य एकारः अस्ति, तर्हि अत्रापि प्रगृह्यसंज्ञा स्यात्। If you delete this math, what will the sutra mean then? We have to take the anuvrati of idudet and pragrhyam. So the ikara, ukara or ekara belonging to an adas shabda
will get pragrihya samya. That will be the meaning of the sutra. Now in amuke, amuke is also adashabda. That is what we saw here. It is a variant of adas shabda which is derived by adding a special pratyaya, but it is still adas, and you have an ekara in the adas shabda. Now this will also hypothetically get pragrihya samya, and you will not be able to do a sandhi. The moment you introduce mat, yada tu asmabhihi mat iti visheshanam diyate. Atra adashabde makarat anantaram ई उ एतौ द्वौ एव वर्णौ भवितुम् अर्हतः. मकाराद् अनन्तरम् एकारः कुत्रापि न भवति. So the moment you introduce the visheshana called mat, that is, that letter has to be preceded by ma. So ekarat purvam atra kakarah asti, makarah nasti. Adashabde kutrapi makarad anantaram ekaraha na drishyate. Makarad anantaram. So yadyapi anuvrittihi iduded iti asti. यदि वयं मात् इति विशेषणं न स्वीकुर्मः तदा तु त्रयाणामपि ईकार ऊकार एकाराणां प्रगृह्यसंज्ञा भवति. तदा अमुके अत्र इत्यत्रापि प्रगृह्यसंज्ञायाः प्राप्तिः भवति. यदा तु मात् इति विशेषणं क्रियते तदा मकारात् परः एकारः कुत्रापि नास्ति. So if you take both variants, the plain adas shabda or the adakas shabda, you will never find an ekara immediately after makara. You will only find ikara or ukara after makara, and only those two will get pragrihya samya. तयोरेव प्रगृह्य संज्ञा भवति, एकारस्य प्रगृह्य संज्ञा न भवति. किमर्थम्? एकारः कुत्रापि मात् परः नास्ति. अतः अमुकेत्र इति इत्यत्र प्रगृह्य संज्ञां निवारयितुं मात् ग्रहणं कृतमस्ति पाणिनिना. So we will see अमुके अत्र. So ईदूदेद् विवचनम् इति सूत्रात् ईदूदेद् इति पदस्य अनुवृत्तिः भवति. तस्य पदस्यैव अनुवृत्तिः भवति. So मकारात् परः एकारः कुत्रापि अदस् शब्दे न भवति. अतः एत् इत्यस्य अनुवृत्तिः अस्ति चेदपि ईकार ऊकारयोरेव प्रगृह्य संज्ञा भवति. अमुके इत्यत्र प्रगृह्य संज्ञा न भवति इति तात्पर्यम्. प्रगृह्य संज्ञा नास्ति, पूर्वरूपं भवति. So द्विवचनम् इत्यस्य अनुवृत्तिः अस्मिन् सूत्रे नास्ति. Forget whether we have mat or not. This sutra does not have dvivachana. That is why the first example given is ami ishaha. Adaso mat ityatra dvivachanasya anuvrittihi nasti. It just says makarat parayoho ikara ukarayoho. Technically, you should also have eight. Iduded iti purnam anuvartate. Adasah makarat paresham ikara ukara ekaraणाम अत द्विवचनम् इति नास्ति. ईकार उकार एकाराणां प्रगृह्य संज्ञा इति अर्थः. किन्तु मकारात् परः एकारः न दृश्यते इत्यतः ईदूतौ प्रगृह्यौ इत्येतावदेव उच्यते. ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रं तु केवलं द्विवचने एव. अदसोमात् इत्यत्र द्विवचनस्य अपेक्षा नास्ति. ओके. अत्र बालः बालकः इत्यादि विषये केचन प्रश्नाः सन्ति. अहम् इदानीं तत् स्वीकर्तुं नेच्छामि, यतोहि तस्य अस्य अत्र सम्बन्धः सर्वथा नास्ति. तत्र अकच् प्रत्ययः न. I just showed that to illustrate स्वार्थे प्रत्ययः अर्थभेदः नास्ति इति. एवमेव अत्रापि अदस् अदकस् एतयोः अर्थभेदः नास्ति.
तर्हि प्रश्नः उत्तरम् अवगतम् इति मन्ये पुनरेकवारं वदामि मात् किम् इति प्रश्नः अस्मिन् सूत्रे मात् इति विशिष्य किमर्थम् उच्यते यदि मात् ग्रहणं नास्ति तर्हि कुत्र समस्या भवति कुत्र प्रयोगे दोषः भवति इति प्रश्नः उत्तरं तु अमुके अत्र इत्यत्र दोषः भवति किमर्थम् अत्र एकारः अस्ति यदि मात् इति विशेषणं न दीयते अधः शब्दे इ उ ए इति त्रयाणामपि प्रगृह्यसंज्ञा प्राप्नोति एवम् अत्रापि प्रगृह्यसंज्ञा प्राप्नोति यदा तु मात् इति विशेषणं दद्मः तदा अत्र मात् परः नास्ति इत्यतः अत्र प्रगृह्यसंज्ञा न भवति अन्यत्र कुत्रापि एकारः मकारात् परः नास्ति अतः मात् परौ ईदूतौ प्रगृह्यौ इति सूत्रार्थः परिष्कृत्य दीयते इति उत्तरम् अन्यः एकः उत्तमः प्रश्नः अस्ति अत्र तस्य उत्तरं इदानीं दातव्यं वा न वा इति कः प्रश्नः इति चेत् वदामि अत्र किञ्चित् क्लेशः अस्ति इत्युक्ते उत्तरं दातुं मम क्लेशः नास्ति किन्तु वृथा कॉम्प्लिकेटेड भवति वा इति अमू इत्यत्र ईदूदे द्विवचनं प्रगृह्यम् इत्यनेनैव कर्तुं शक्यते किल इति प्रश्नः यतोहि किमस्ति अत्र ऊकारान्तं द्विवचनम् अस्ति असौ अमू अमी इत्यत्र अमू इति ऊकारान्तं द्विवचनम् अस्ति तर्हि ईदूदे द्विवचनं प्रगृह्यम् यथा विष्णु इत्यत्र कृतम् एवम् अत्रापि कर्तुं शक्यते किल अदसो मात् इति किमर्थम् इति प्रश्नः तत्र वस्तुतः उत्तरम् अस्ति तत्र कर्तुं न शक्यते इत्येव उत्तरम् तदर्थम् अधः शब्दस्य रूपाणि कथं भवन्ति इति ज्ञातव्यम् तत्रैव क्लेशः तत्र अदसोसेर् दादुदो महा इति सूत्रमस्ति तच्च सूत्रं त्रिपाद्याम् अस्ति so this has something to do with the पूर्वत्रा सिद्धम् अत्र 8 to 80 इत्यत्र इदं न दत्तम् अत्र इदं सूत्रम् अस्ति 8 to 80 इति अनेन सूत्रेण अहं बहु संक्षेपेण दर्शयामि अदस् शब्दः अस्ति अधः शब्दात् द्विवचने प्रत्ययः क्रियते औ इति प्रत्ययः क्रियते अधः शब्दात् प्रथमा विभक्तौ द्विवचने औ इति प्रत्ययः तत्र मध्ये बहूनि कार्याणि भवन्ति अदौ इति भवति तत्र अदौ इति यदा क्रियते यथा रामौ यथा तौ तद् शब्दः तौ इति भवति एतद् शब्दः एतौ इति भवति एवम् अधः शब्दः अदौ इति भवति तत्र मध्ये कानिचन सूत्राणि सन्ति सर्वाणि सूत्राणि सपादसप्ताध्याय्यां सन्ति इदानीं किं भवति अनेन सूत्रेण अदसोसेर् दादुदो महा इत्यनेन दकारस्य मकारादेशः क्रियते मकारात् परस्य औकारस्य ऊकारादेशः क्रियते सो अदौ इत्यस्ति अनेन त्रिपादीस्थेन सूत्रेण 8 to 80 अनेन सूत्रेण दकारस्य स्थाने मकारादेशः क्रियते औकारस्य स्थाने ऊकारादेशः क्रियते अमू इति रूपं भवति किन्तु इदं त्रिपाद्याम् अस्ति चेत् किं पूर्वत्र असिद्धम् इत्युक्ते इदं पूर्वत्र सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा इत्युच्यते ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रं कुत्र अस्ति प्रथमाध्याये प्रथमपादे 11 सूत्रम् इदं सूत्रं यदा पश्यति तदा किं पश्यति अदौ इत्येव पश्यति अमू इत्यत्र
मकारः ऊकारः यः कृतः सः असिद्धः भवति। असिद्धः भवति चेत् ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन प्रगृह्यसंज्ञा न भवति. So as far as idude dvivachanam pragrihyam is concerned, it sees adau and it says there is no ukara. I need an ukaranta dvivachana to apply. Here I see aukara. Just like Ramau does not get pragrihya samnya, adau will not get pragrihya samnya. Kintu adasomat iti sutre tadapi सपार सप्ताध्यायामेव अस्ति किन्तु विशिष्य किं बोधितमस्ति अदसः मकारात् परः ऊकारः इति यदा अदशब्दे मकारः इत्युच्यते तत्र मकारः कथं भवति इति अनेन सूत्रेण ज्ञायते. सो पूर्वत्र सिद्धम् इति असिद्धत्वस्य अपवादः अस्ति आश्रयात् सिद्धत्वम्. So when a sutra in Sapada Saptadhyayi directly depends on something done in the Tripadi. For example, Adasomat, assuming that sutra is there, it will try to find its, Lakshya. Where can I apply? What does it need to apply? It needs a makara in Adashabda. And where does that makara come? A makara in Adashabda always comes only by this sutra. There is no makara in Adashabda without this sutra. So if this sutra is asiddha, adasomat iti sutram vyartham. It cannot find any target because it is directly dependent on the makara in adas. Adasomat iti sutre vishishya makarat iti uktatvat एतत् सूत्रं जानाति अमु इत्यत्र मकारः अस्ति तस्मात् परः ऊकारः अतः प्रगृह्य संज्ञा भवति. ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रस्य दृष्ट्या तु इदम् असिद्धम्. अतः अमु इत्यत्र अदसोमात् इत्यनेनैव प्रगृह्य संज्ञा भवति न तु ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन. So asiddhatva operates at multiple levels in multiple ways, but it's a very interesting study to see how asiddha astu. Idanim atra prashnaha. Isn't that an apavada to asiddhatvam? Yes, it is, as in there are several restrictions or constraints on where asiddhatva operates and where asiddhatva does not operate. So that is one of the places. There are a few other cases, I mean lots of other cases where asiddhatva does have exceptions. Okay. एकमेव प्रश्नं एकः एव प्रश्नः अत्र अस्ति तस्य उत्तरं दत्वा अग्रे गन्तुम् इच्छामि. How do we know in idude dvivachanam pragrihhyam the e, u, a are the last varnas of the shabda, any paribhasha? See, the thing is, what we are saying is dvivachanam. What is dvivachanam? Dvivachanam iti pratyayah asti. Pratyayah kutra bhavati prakrutehe anantaram bhavati. Api cha dvivachanasya visheshanam asti idudet. Yena vidhis tadantasya iti purvameva drishtam. So, e, u, a qualified dvivachana. तत्र ईकारान्तं द्विवचनम् ऊकारान्तं द्विवचनम् एकारान्तं द्विवचनम् इति भवति. अतः द्विवचन प्रत्यय ending in ikara means that ikara is at the end of the word, because you have the prakriti pratyaya, at the end of the pratyaya you have ikara. अतः तत्र अन्ते एव भवति, अन्यत्र न भवति इति ज्ञायते. Okay. अस्तु अग्रे गच्छामः. सूत्रद्वयं ज्ञातम्. ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन ईकारान्त उकारान्त एकारान्त द्विवचन शब्दानां वस्तुतः द्विवचनस्य प्रगृह्य संज्ञा भवति. तत्र अचिपरे प्लुत प्रगृह्य अचिनित्यम् इत्यनेन प्रकृतिभावः भवति. द्वितीयं सूत्रमस्ति अदसोमात्. अदस् शब्दे मकारात् अनन्तरम् ऊकारः ईकारो वा अस्ति चेत्
अमू अमी इत्यत्र अनेन सूत्रेण प्रगृह्य संज्ञा भवति प्लुतप्रगृह्य अचिनित्यम् इति प्रकृतिभावः सर्वत्र यद्यत् सूत्रं प्रगृह्य संज्ञां बोधयति तत्र अग्रे प्लुतप्रगृह्य अचिनित्यम् इत्यपि योजनीयम् केवलं संज्ञां स्वीकृत्य किमपि कर्तुं न शक्नुमः संज्ञायाः किं प्रयोजनं तत्र प्रकृतिभावः भवति इति प्रयोजनं भवति अस्तु अत्र केचन प्रश्नाः सन्ति कुत्र सन्धिः भवति कुत्र न भवति एतावता यदवगतं तदाधारेण उत्तरं लिखन्तु इत्युक्ते किं चिन्तनीयम् ईदूदे द्विवचनं प्रगृह्यम् इति इत्यस्य अवकाशः अस्ति वा अथवा अदसोमात् इत्यस्य अवकाशः अस्ति वा इति विचिन्त्य तयोः अवकाशः अस्ति चेत् सन्धिः न भवति तयोः अवकाशः नास्ति चेत् सन्धिः भवति कः सन्धिः सन्धिसूत्रं तु एतावता अधीतम् एतत् सर्वं पठामः चेत् किं प्रयोजनं सन्धिसूत्राणि सर्वाणि अत्यन्तं सुलभानि इति भासते शास्त्रे तु सर्वदा तथैव अग्रे अग्रे गच्छामः चेत् किं प्रयोजनं पूर्वतनं बहु सुलभम् इति ज्ञायते अतः अग्रे गन्तव्यम् इत्येव तात्पर्यम् even though what we are studying right now seems complicated the fact is it gets more and more either complicated or interesting as we move ahead but also when we keep repeatedly applying the previous ones become more and more easy